हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः श्रीकामेशनित्यामावाहयामि स्थापयामि पूजयामि ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं श्रीभगवान् नित्यामावाहयामि स्थापयामि पूजयामि अश्वपूर्वामरथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मादेवीर्जुषतां श्रीनित्यक्लिन्ना नित्यामावाहयामि स्थापयामि पूजयामि ओं कांसोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सदां पद्मवर्णां तामिहोपह्वये श्रियं श्रीभैरुण्णा नित्यामावाहयामि स्थापयामि पूजयामि चन्द्रां प्रभासां यशसाज्ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां ऋणे वहिनीमाशी नित्यामावाहयामि स्थापयामि पूजयामि आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः इति महावज्रषि नित्यामावाहयामि स्थापयामि पूजयामि ॐ उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे इति शिवदूती नित्यामावाहयामि स्थापयामि पूजयामि शुक्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां नृत मे गृहात् इति त्वरिता नित्यामावाहयामि स्थापयामि पूजयामि गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् इति कुलसुन्दरी नित्यामावाहयामि स्थापयामि पूजयामि मनसः काममाकोतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्महि श्रीः श्रेयतां यशः इति नित्यामावाहयामि स्थापयामि पूजयामि कर्धमेन प्रजाभूता मयि सम्भवकर्धमा श्रियं वासये मे कुले मातरं पद्ममालिनीम् इति नीलपताका नित्यामावाहयामि स्थापयामि पूजयामि ओं आपश्रुजन्तस्निग्धानि चक्लीतपसमे गृहे च देवीं मातरं श्रियं वासये मे कुले श्रीविजया नित्यामावाहयामि स्थापयामि पूजयामि आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः इति सर्वमङ्गला नित्यामावाहयामि स्थापयामि पूजयामि आर्द्रां ह्यकर्णीं विष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः इति ज्वालामालिनित्या आवाहयामि स्थापयामि पूजयामि ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानहम् इति विचित्रा नित्यामावाहयामि स्थापयामि पूजयामि महानित्या मूलेन आवाह्य श्रीमहानित्यामावाहयामि स्थापयामि पूजयामि ओं असुनीते पुनरस्मा आसुचक्षुः पुनः प्राणमिहनो देहि भोगं जोक्पस्येव सूर्यमुचरन्दमनुमते मलयानस्वस्य अमृतं वै प्राणामृतमावह प्राणानेव यथास्थानमुपव्यते षोडशनित्यामावाहयामि स्थापयामि पूजयामि स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव मम अभिमुखो भव स्थिरासनं कुरु प्रसीद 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 भगवती सर्वात्मिका यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन दीपेऽस्मिन् सन्निधिं कुरु षोडशनित्या पूजां च करिष्ये ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः श्री षोडशनित्या देवताभ्यो नमः इति आवाहयामि स्थापयामि पूजयामि ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं श्री षोडशनित्या देवताभ्यो नमः इति नवरत्नखचित हेमसिंहासनं भावयामि समर्पयामि अश्वपूर्वां रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीर्जुषतां श्री षोडशनित्या देवताभ्यो नमः इति पादयोः पाद्यं समर्पयामि ॐ कांसोस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सिदां पद्मवर्णां तामिहोपह्वये श्रियं श्री षोडशनित्या देवताभ्यो नमः इति हस्तयोः अर्घ्यं समर्पयामि चन्द्रां प्रभासां यशसाज्ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे निशितां तां ऋणे श्री षोडशनित्या देवताभ्यो नमः इति मुखे आचमनीयं समर्पयामि अथ शुद्धोदकस्नानम् ॐ आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः
इति शुद्धोदकस्नानम् ओम आपोहिष्टामयो भुवस्तानुपूर्जेत धातनामहेरणाय चक्षसे यो वश्यवतमो रसस्तस्य भाजयते हनः औषधीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपोजनयधा जनः इति शुद्धोदकस्नानं समर्पयामि श्री षोडशनित्यादेवताभ्यो नमः इति शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते शुद्ध आचमनीयं समर्पयामि उपैतुमां देवसकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे श्री षोडशनित्यादेवताभ्यो नमः इति वस्त्रद्वयं समर्पयामि वस्त्रान्ते शुद्ध आचमनीयं समर्पयामि श्री षोडशनित्यादेवताभ्यो नमः ॐ क्षुप्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां मे गृहात् इति यज्ञोपवीतं धारयामि यज्ञोपवीतान्ते शुद्ध आचमनीयं समर्पयामि गन्धद्वारां दुरादर्श्यां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् अथ षोडशनित्यादेवताभ्यो नमः इति गन्धं धारयामि गन्धस्योपरि अलङ्कारणार्थम् अक्षतान् समर्पयामि हरिद्राचूर्णं कुङ्कुमलेपनं समर्पयामि ओम मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपवर्णस्य महिषीः श्रीतामेशः श्री षोडशनित्यादेवताभ्यो नमः इति सर्वाभरणार्थे अक्षतान् समर्पयामि कर्धमेन प्रजाभूता मयि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् माता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा ॐ आपसृजन्तु स्निग्धानि चिक्लीतवशमे गृहे निच देवीं मातरं श्रियं वासये मे कुले षोडशनित्यादेवताभ्यो नमः इति धूपमाग्रापयामि आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः षोडशनित्यादेवताभ्यो नमः इति साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि षोडशनित्यादेवताभ्यो नमः इति कर्पूरानन्दनीराजनं समर्पयामि सन्ततश्रीरस्तु समस्तसन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु षोडशनित्यादेवताभ्यो नमः इति कर्पूर आनन्दनीराजनं दर्शयामि आनन्दनीराजनानन्दं शुद्ध आचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर शंभो शंकर श्रीमद्रमारमण गोविंदो हरि।